ఓం ప్రకటిత పరబ్రహ్మదత్వం యువానం వరజిష్ఠాం తే వసదృశిగణైః ఆవృతం బ్రహ్మనిష్టైః ఆచార్యేంద్రం కరగలిత చిన్ముద్రమానందమూర్తిం స్వాత్మారామం ముదితవదనం దక్షిణామూర్తిమీడే విశ్వం దర్పణ దృశ్యమాన నగరి తుల్యం నిజాంతర్గతం మానమేవాద్వయం తస్మై శ్రీ గురుమూర్తయే ఓం हेला निर्मित धूम्रलोचवदने हे चण्डमुण्डार्ति शेषीकृत रक्तबीजतनुजे शुम्भध्वंसिनि सिंहरासु दुरितं दुर्गे नमस्तेऽम्बिके कल्लोलोल्लसितामिताब्धिलहरे मध्ये विराजाट्योज्ज्वले रत्नस्तंभ सहस्र निर्मित सभा मध्ये विमानोत्तमे चिन्तारत्न विनिर्मिते जननिते सिंहासनं भावये दक्षिणामूर्तये नमः मेधादेव्ये नमः वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थाय मे पुष्पाक्षतान् समर्पयामि श्रेष्ठाय नमो वेदार्थे पुष्पाणि समर्पयामि रुद्राय नमः आभरणार्थे बिल्वदला नमः ओम पिनाकिने नमः ओम शिशुशेखराय नमः ओम वामदेवाय नमः ओम विरूपाक्षाय नमः ओम कवर्तिने नमः ओम नीलमुद्राय नमः कपालिने नमः भीमाय नमः परशुहस्ताय नमः मृगपाने नमः जनाधाराय नमः कैलासवासिने नमः कवचने नमः कठोराय नमः त्रिपुराय नमः सर्वमयाय नमः त्रये मूर्तये नमः ईश्वराय नमः सोमसूर्याग्निरोचनाय नमः अभिषे नमः यज्ञमयाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्दर्शाय नमः गिरीशाय नमः अनघाय नमः भुजंगभूषणाय नमः गिरिध्वनिने नमः निवासये नमः प्रियाराधये नमः भगवते नमः मृत्युंजयाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेन जनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्थानवे नमः अहिर्बुद्ध्याय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुद्ध विग्रहाय नमः खंडपरशवे नमः जाय नमः पाशुमोदकाय नमः पुटाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः स्वयंभुवे नमः भुवनेश्वराय नमः श्री भुवनेश्वरी समेत रामलिंगेश्वर स्वामी देवताभ्यो नमः मेधादक्षिणामूर्तये नमः नानाविधपरिमल पत्रपुष्पाक्षतान् समर्पयामि नमस्करोमि धूपम् मेधादक्षिणामूर्तये नमः नानाविधपरिमल पत्रपुष्पाक्षतान् समर्पयामि नमस्करोमि सार्जमेघास्तु संयुक्तं वह्निनायोजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्यादीपं प्रयच्छामि देवाय परमात्मने त्राहि मान्नरगाद्घोरात् विद्युज्योतिर्नमोऽस्तुते साक्षात् स्थापितप्रत्यक्षदीपं दर्शयामि मेधादक्षिणामूर्तये नमः साक्षात् स्थापितप्रत्यक्षदीपं दर्शयामि धूपदीपान्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् ओं भूर्भुवः स्वः समानाय स्वां ब्रह्मणे महाभ्यमध्यामदाचारयामि शुद्ध आचमनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलार्थाय मे पुष्पाणि समर्पयामि अघोरेभ्य नीराञ्जनम् ओम
भगवान की जय। भवति नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं जनकं हरिं विश्वमेवेदं पुरुषस्तद्विष्णुपदेवते। नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयते विवा अंतर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगं समुद्रेन्दं विश्वशम्भुवं विष्णुलं भृत्याघोषसन्निभं तस्यां ते शिशिरगं सूक्ष्मिन्दस्मिन् सर्वं प्रतिष्ठितं नमस्तकः तस्य मध्ये मन्निशिखा अनीयोर्ध्वाव्यवस्थितः नीलतो यतमध्यस्तात् विद्युल्लेखे भास्वरा नीवालशोकमत्तन्वी पीताभास्वत्यनोपमा तस्या शिखाया मध्ये सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाय भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्या ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाज्ञकालाय कालाज्ञरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्रीमेधादक्षिणामूर्तये नमः वेदोक्त सुवर्ण दिव्य मंत्रपुष्पांजलिं समर्पयामि प्रदक्षिणाలు చేసుకోండి అందరూ కూడా జన్మాంతర గుణానిక దాని దాని గ్రహించి ప్రదక్షిణ పదే పదే పాపం పాపకర్మాం పాపాత్మావాపదం భవ రాహిమా కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వర ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి శిరసు వయామి నమస్కరోమి నమస్కారం చేసుకొని చెప్పండి అందరూ కూడా ఆయుర్దేహి పంచ దేహి మే పుత్రాన్ పౌత్రాన్ ప్రపౌత్రాంశ్చ దేహి మే పరమేశ్వర ప్రార్థన నమస్కారాన్ని సమర్పయామి చిత్రమాచ్ఛాదయామి జామరాభ్యాం వేదయామి నృత్యం దర్శయామి గీతం శ్రావయామి శ్రీ మేధా దక్షిణామూర్తి స్వామి దేవత